नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डम् दशाधिकशततमः सर्गः। इक्ष्वाकुवंशकीर्तनम्। क्रुद्धमाज्ञाय रामं तु वसिष्ठप्रत्युवाचः। जाबालिरपि जानीते लोकस्यास्य गदागतिं निवर्तयितु कामस्तु त्वामेतद्वाक्यमुक्तवान्। इमां लोकसमुत्पत्तिं लोकनाथ निबोध मे। सर्वं सलिलमेवासीत् पृथिवी यत्र निर्मिता। ततः समभवत् ब्रह्म स्वयंभूर्दैवतैः सह। स वराहस्ततो भूत्वा प्रोज्जहार वसुन्धराम्। असृजच्च जगत् सर्वं सह पुत्रैः कृतात्मभिः। आकाशप्रभवो ब्रह्म शाश्वतो नित्याव्ययः। तस्मान् मरीचि संजज्ञे मरीचे कश्यपः सुतः। विवस्वान् कश्यपाज्जज्ञे मनुर्वैवस्वतः सुतः। स तु प्रजापतिः पूर्वम् इक्ष्वाकुस्तु मनोसुतः। यस्येयं प्रथमं दत्ता समृद्धा मनुना मही। तम् इक्ष्वाकुमयोध्यायां राजानं विद्धि पूर्वकम्। इक्ष्वाकोस्तु सुतः श्रीमान् कुक्षिरित्येव विश्रुतः। कुक्षे रतात्मजो वीरः विकुक्षिरुदपद्यत। विकुक्षेस्तु महातेजाः बाणपुत्र प्रतापवान्। बाणस्य तु महाबाहुः अनरण्यो महायशाः। नानावृष्टिर्बभूवास्मिन् न दुर्भिक्षं सतां वरे। अनरण्ये महाराजे तस्करो नापि कच्छन। अनरण्यान् महाबाहुः पृथुराजा बभूवः। तस्मात् पृथोर्महाराजः त्रिशङ्कुरुदपद्यत। ससत्यवचनाद्वीरः सशरीरो दिवं गतः। त्रिशङ्कोरपवत्सूनुः दुन्दुमारो महायशाः। दुन्दुमारान् महातेजाः युवनाश्वो व्यजायत। युवनाश्वसुतः श्रीमान् मान्दाता समपद्यत। मान्दातुस्तु महातेजाः सुसन्धिरुदपद्यत। सुसन्धेरपि पुत्रौ द्वौ ध्रुवसन्धिप्रसेनजित्। यशस्वी ध्रुवसन्धेस्तु भरतो रिपुसूदनः। भरदात्तु महाबाहोः असितो नाम जायत। यस्यैते प्रतिराजान उदपत्यन्त शत्रवः। हैहयास्दालजङ्काश्च शूराश्च शशिबिन्दवः। तांस्तु सर्वान् प्रतिव्यूह्य युद्धे राजा प्रवासितः। स च शैलवरे रम्ये बभूवाभिरतो मुनिः। द्वे चास्य भार्ये गर्भिण्यौ बभूवतुरिति श्रुतिः। एका गर्भविनाशाय सपत्न्यै गरलं ददौ। भार्गवच्यवनो नाम हिमवन्तमुपाश्रितः। तं ऋषिं समुपागम्य कालिन्दी त्वव्यवादयन्। सतामभ्यवदद्विप्रः वरेप्सुं पुत्रजन्मनि। पुत्रस्ते भविता देवी महात्मा लोकविश्रुतः। धार्मिकच्च सुशीलच्च वंशकर्तारिसूदनः। कृत्वा प्रदक्षिणं सातु मुनिं तमनुमान्य च। पद्मपत्रसमानाक्षं पद्मगर्भसमप्रभं। ततः सा गृहमागम्य देवी पुत्रं व्यजायत। सपत्न्या तु गरस्तस्यै दद्दो गर्भजिगांसया। गरेण सहतेनैव जातः स सगरोऽभवत्। स राजा सगरो नाम यः समुद्रमगानयन्। इष्ट्वा पर्वणि वेगेन त्रासयन्तमिमा प्रजाः। असमञ्जस्तु पुत्रोऽभूत् सगरस्येति न श्रुतम्। जीवन्नेव स पित्रा तु निरस्तपापकर्मकृत्। अंशुमानिति पुत्रोऽभूत् असमञ्जस्य वीर्यवान्।
दिलीपोऽंशुमतः पुत्रः दिलीपस्य भगीरथः भगीरथात् ककुस्तस्तु काकुस्तायेन विश्रुताः ककुस्तस्य च पुत्रोऽभूत् रघुर्येण तु राघवाः रघोस्तु पुत्रस्तेजस्वी प्रवृद्धः पुरुषादकः कल्माषपादसौदास इत्येवं प्रथितो भुवि कल्माषपादपुत्रोऽभूत् चङ्कणस्त्विति विश्रुतः यस्तु तद्वीर्यमासाद्य सहसेनो व्यनीनशत् शङ्कणस्य च पुत्रोऽभूत् शूरश्रीमान् सुदर्शनः सुदर्शनस्याग्निवर्ण अग्निवर्णस्य शीघ्रगः शीघ्रगस्य मरुपुत्रः मरोपुत्रः प्रशुश्रुकः प्रशुश्रुकस्य पुत्रोऽभूत् अम्बरीषो महाद्युतिः अम्बरीषस्य पुत्रोऽभूत् नहुषः सत्यविक्रमः नहुषस्य च नाभागः पुत्रः परमधार्मिकः अजश्च सुहृदश्चैव नाभागस्य सुतावुभौ अजस्य चैव धर्मात्मा राजा दशरथः सुतः योजित्वा वसुधां कृष्णां दिवं शासति स प्रभुः तस्य ज्येष्ठोऽसिदायातः राम इत्यभिविश्रुतः तद्गृहानस्वकं राज्यम् अवेक्षस्व जनं नृप इक्ष्वाकूणां हि सर्वेषां राजा भवति पूर्वजः पूर्वजेनावरपुत्रः ज्येष्ठो राज्येऽभिषिच्यते स राघवानां कुलधर्ममात्मनः सनातनं नाद्य विहन्तुमर्हसि प्रबोधरत्नामनुषादिमेदिनि प्रबोधराष्ट्रां पितृवन्महायशः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे इक्ष्वाकुवंशकीर्तनं नाम दशाधिकशततमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।